ओम श्री गुरुभ्यो नमः। हरि ओम। ओम प्रेष्ठं वो अतिथिं स्तुषे मित्रमिव प्रियम् अग्निं रथन्न वेद्यं कविमिव प्रचेत संयं देवासो अधद्विता निमर्त्ये एष्वा ददुः त्वञ्यविष्टदाशुषो नॄन् स्पा आहि शृणुधि गिराः रक्षा आतोकमुतत्मना कया आते अग्ने अंगिर ऊर्जो न पादुपस्तुतिं वरा आय देवमन्यवे दाशे मकस्य मनसा यज्ञस्य सहसो यहो कदुवोच इदं नमः अधा त्वं हि नस्करो विश्वा अस्मभ्यं सुक्षितेः वाजद्रविणसो गिराः कस्य नूनं परेण सोधियो ओजिन्वसिदं पते गोषा आता यस्य ते गिराः तं मर्जयन्त सुक्रतुं पुरो यावा आनमाजिषु स्वेषु क्षयेषु वाजिनम् क्षेति क्षेमे एभिः साधुभिर्न किर्यं घ्नन्ति हन्ति यः अग्ने सुवीर एधते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।